विषयः व्याकरणे धात्वर्थविचारः। प्रस्तोत प्राचार्यः रामयत्नशुक्लः वाराणसी। अत्र प्रतिपाद्यविषयाः एवं भवन्ति। प्रथमतः उपोद्घातः भवति। शब्दब्रह्मणः जगत्सृष्टिः प्रस्तूयते। स्फोटविधाः उच्यन्ते। तत्र च वाक्यस्फोटस्य प्राधान्यं प्रतिपाद्यते। सर्वं शब्दजातं धातुजन्यम् इति निरूप्यते। एतदनन्तरं धातुत्वनिर्वचनं धात्वर्थः फलव्यापारयोः भवति इति तत्र प्रमाणप्रदर्शनं च क्रियते। एतदनन्तरं भूवादयो धातवः तथा सनाद्यन्ता धातवः इति सूत्रयोः विवरणं क्रियते। अनन्तरं फलत्वव्यापारत्वलक्षणपरिष्कारश्च क्रियते। एतदनन्तरं क्रियानिर्वचनं तत्र वाक्यपदीयकारिकाविवरणं च क्रियते। ततः परं वाचकतावच्छेदकत्वनिर्णयः विचार्यते। तदनु धात्वर्थ आख्यातार्थविचारः प्रवर्तते। अन्ततः लकारार्थनिरूपणं क्रियते।